ఈరోజు పాంచజన్యం అకాడమీ నుంచి మా స్టూడెంట్స్ 16వ అధ్యాయం రిసైటేషన్ చేయబోతున్నారు. అనన్య, మోక్షిత్, రోహిత్, వేదాంశ్. అనన్య స్టార్ట్ చేయమ్మా. ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः। दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तदार्जवम् अहिंसा सत्यमः त्यागः शान्तिरपैशुनम् भूतेष्वलोलुप्त्वं मार्दवं हीरचापलं तेजः क्षमा धृतिः शौचम् अद्रोहो नादिमानिता भवन्ति सम्पदं दैवीम् अपि च तस्य भारत दम्भो दर्पोऽभिमानस्य क्रोधः पारुष्यमेव च अज्ञानं चापि जातस्य पार्थसम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशे प्रोक्तः आसुरं पाद मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्प्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवस्तभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः श्रेयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहा गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपासिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशशतैर्बद्धाः काम क्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आड्योऽभिजनवानस्मि कोऽन्योऽस्ति तदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्तः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं निशतः शूरान् संसारेषु नराधमान् क्षिपां यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः काम क्रोधस्तदा लोभः तस्मादेतस्त्रियं च जेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनि श्रेयः ततो याति परां गतिं यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहारसिम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम షోడశోऽధ్యాయः థ్యాంక్ యూ. బాగా చెప్పానన్నా అనన్య, చాలా బాగా చెప్పావు. నెక్స్ట్ వేదాంశ్ చెప్పినానా. నెక్స్ట్ నువ్వు స్టార్ట్ చేయి. ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुर संपद्विभाग योगः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धि ज्ञानयोग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम्
मार्दवं ह्रीरचापलं तेजः क्षमादति शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्भोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं च अभिजातस्य पार्थसम्पदमासुरी दैवी सम्पद्विमोक्षाय निबन्धायासुरी मता माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरश प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं हिमन्यत्कामहैतुकम् एतां दृष्टिमवष्टप्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं नम्पमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावति निश्चिताः आशापाशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्धसञ्चयान् इदमद्य मया लब्धम् हिमन् प्राप्स्ये मनोरथम् इदमस्ति इदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आट्योऽभिजनवान् अस्मि मोन्योऽसि चतुषो मया यक्षे दास्यामि मोदिष्ये नित्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु रतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्पेनाविधिपूर्वकम् अहङ्कारं बलं दर्भं कामं क्रोधं च संस्थिताः कामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं शतः क्रूरान् संसारेषु नराधमान् क्षिपां यजस्तमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामत्प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तदा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनश्रेयः ततो याति परां गतिं यस्यास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यौ व्यवस्थितौ ज्ञात्वा शास्त्रविभानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम షోడశోऽధ్యాయः థ్యాంక్ యూ చాలా బాగా చదివా నాన్న వేదాంశ్ చాలా బాగుంది బాగా చదివా కీప్ Thank నెక్స్ట్ మోక్షిత్ ॐ श्रीकृष्णाय परमात्मने नमः अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं च संशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तव अर्जवम् अहिंसा सत्यमक्रोधः शागश्चन्तिर्पैशुनं दया भूतेषु लोलुप्तं मार्दवं हीरचापलं दैत्यक्षमस्तौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवी अभिजातस्य भारत दम्भो भूतसर्गो लोकेऽस्मिन् दैव असुर एव च दैवो विस्तरश प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमपरिस्तं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं
मुञ्जित्कामहैतुकम् एतां दृष्टिमोस्तभ्य नष्टात्मानोपबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य स्फुरं नवमानमदान्विताः मोहागृहीतसग्राहान् प्रवर्तन्ते च व्रताः चिन्तामपरमेयाञ्च प्रलयान्तमुपाश्रिताः कामोपभोगपरमाः एतावदेव निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसंशयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्ति द्वये मे भविष्यति पुनर्धरम् असौ मया हतशत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आद्योऽभिजनवानस्मि जन्मेषु सदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्तज्ज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः शब्दाः धर्मानवदान्विताः यन्ते नाम यज्ञैस्ते तन्तेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामन्तपरदेहेषु प्रद्विषन्तोऽप्यसूयकाः तानहं क्रूरान् संसेरेषु नराधमान् पिबामि जलसमसुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मुदा जन्मनि जन्मनि मामाप्राप्यैव कौन्तेय ततो यान्ति तमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं च ते एतैर्विमुक्तो कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनिश्चयः ततो याति परां गतिम् ये शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिं तस्मात् शास्त्रं पुराणं ते कार्याकार्ये व्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। బాగా చెప్పాను నాన్న, బాగా చెప్పారు. రోహిత్ బాగా చెప్పు. ఓం శ్రీ పరమాత్మనే నమః. స్లోగా చెప్పు నాన్న. ఓం శ్రీ పరమాత్మనే నమః. रसोऽध्यायः दैवासुरसम्पद्विभागयोगः. श्रीभगवानुवाच हविंसस्तसंसुतिः ज्ञानयोगवसतिः दारनमशयनिश्च स्वाध्यायस्य आद्वम् अहिंसाशतमकृतः पैहिनं तया भूतिषि लोलुतं माधवं हि चापलं స్లో చెప్పు నాన్న, కొంచెం స్లోగా చెప్పు రోహిత్, స్లోగా చెప్పు. तेजः क्षमारसौचम अद्रोहो नातिमायता भवति सम्पदं दैवी अव्याचस्य वार्ता दो भूता सर्गो लोकेस्मिन् शम्भो दैव आसुर एव च दैवो सस्य प्रोक्तः आसुरं पार्थमेष्ण दैवी सम्प्रमोक्षाय निमन्दाय सुरीमता मातृ सम्पदं दैवी अभियातोऽसि पाण्डवा दो भूता सर्गो लोकेस्मिन् दैव आसुर एव च दैवो विशेषभक्तः आसुरं पार्थमेष्ण प्रवृत्तिं च निवृत्तिं च नानाविधरासुराः नासत्यं नापि चाचाराः सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते ग्राहुनीश्वरम् अपरस्परसम्भूतं किं ईतां दृष्टिमोस्तभ्य स्थानमानोपबुद्धयः प्रभवन्युग्रकर्मणः क्षयाय जगतो हिताः काममाश्रित्य स्फुरं नवमानमदान्विताः मोहागृहीतसग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तनमाप्रमेया च प्रलयेनाव्यवन्ति च प्रलयान्तामुपाश्रिताः तावदति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेन तत्संशयान् इदमद्यमायुधम् इमं प्राप्ते मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धरम् असो मया हतशत्रुः हनिष्ये च परान्पि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान्
आजो बिनो आस्मि कोनुसीसर सोमय इक्षिदाशवनोरिसि इत्तज्ञान मोहिताः अनेकचित्तवर्णान्ताः मोहजाल समावृताः प्रसक्ता कामभोगीषु पतन्ते नरकेषु च संभवा आत्मसंभव आत्मसंवा आत्मसंवात्तना दान ధనమానమదాన్వితాः धनमान मदान्विताः यजन्ते नाम यज्ञस्ते तान దంభేన విధిపూర్వక दम्मेन బంధేన విధిపూర్వకం దంభేన విధిపూర్వకం दम्मेन विधिपूर्वकं మర్చిపోయామేంట్రా అహంకారం అహంకారం ఎంత हम कर्मलं दर्पं कामक्रोध परायणाः इह देखम वो కామం క్రోధం చ సంశ్రితాः कामक्रोधपरा సమస్యతః समस्थितः अहं मामा మామాత్మపరదేహేషు ప్రవిద్ధిష్టం చూసమ్మ చెప్పు ప్రవిద్ధాష్టో प्रविदिष्ट भूयस्काः మర్చిపోయావని తానాహం చెప్పు तानहं दुष्ट क्रूरान् संसारेषु नादमान् क्षिपाम्यजस्रमस्वान् आसुरीष्वेव योनिषु आसुरीयोनिमोपन्नाः मुदा जन्मनि मामा प्राप्यैव कौन्तेय తతో ततो यान्त्यादमां गतिम् మర్చిపోయాను त्रिविधं नरकस्येदं द्वारं नासनमात्मनः కామ कामः కామ క్రోధ कामक्रोध తథా లోభ कामक्रोध లోభః शतलोभः తస్మాత్ तस्मादेतत्रं त्यजेत् లోపల సరిగా చెప్పు एतर्मुक्त कौन्तेय तदोतामामि తమోద్వారై స్త్రీభిర్నరః శ్రీ తమోద్వారై స్త్రీభిర్నరః तमोद्वारे नरः आचरत्यं मनुष्यः ततो याति परां गतिं यस्सा शब्दमुष्टिस्ते वर्तते कामकार्तः न स सिद्धिमानोति निष्कं न परां गतिं तस्मात् शास्त्रं प्रमामन्ते कार्याकार्यव्यस्ततौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्षि ओम तत्सत् श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे संवादे दैवासुर संपरिभागे योगो नाम షోడశోऽధ్యాయः కొంచెం స్లో చెప్పాలన్నా ఇంకొంచెం ప్రాక్టీస్ చేయాల్సింది బాగా ఓకే టెస్ట్ కూడా అయిపోయింది మళ్ళీ మర్చిపోయాడు మేడం అదే